येनाक्षरसमाम्नाजमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धौता किलः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। So first, today we'll start with those who have memorized the second pada. Kindly raise your hand. ये ये कण्ठस्थीकृतवन्तः those who have memorized, kindly raise your hand. कोऽपि नास्ति वा? No one has memorized, is it? मुत्तुलक्ष्मी भगिनी? इदानीमपि प्रथमपादस्य अन्तिमे एव अस्मि। एवं वा, अस्तु। एतस्मिन् समये बहवः न कृतवन्तः। विहान् कण्ठस्थीकृतं वा? 90 सूत्रास्। कुत्र? द्वितीये पादे 90 सूत्राणि वा? द्वितीये वा प्रथमे वा? न श्रुतं। द्वितीये पादे। प्रथमपादं पूर्णतः कृतं वा? आमण्ण। अस्तु। अन्यः श्रीविद्या इतोपि नागता। अरुण कुमार महोदयः अस्ति वा? अरुण कुमार महोदय, he is also not there. देवव्रतः नास्ति. Many have not joined. Okay, we'll see. Okay then, we'll do the Parayana Abhyasa then. We'll do the second pada. कोऽपि वक्तुमिच्छति वा? अखिला शेषाद्रि भगिनी. अखिला भगिनी। नमस्ते महोदय। नमस्कारः। जनपदे लुप् वर्णादिभ्यश्च शर्करा यावा ठक् छौ च नद्यां मतुप् मध्वादिभ्यश्च कुमुदनडवेतसेभ्योऽड्मतुप् नडशादाड्वलच शिखाया वलच उत्करादिभ्यश्चः नडादीनां कुक्च। महोदय कृपया उपरि करोतु। शेषे राष्ट्रावारपाराद्घर्खौ ग्रामाद्यखन्यौ कत्र्यादिभ्यो ढकै कुलकुक्षिग्रीवाभ्यः श्वास्यलङ्कारेषु नद्यादिभ्यो ढक दक्षिणा पश्चात्पुरसस्त्यक कापिष्याष्फक रङ्कोरमनुष्येण च दुप्रागपागुदप्रतीचो यत्। धन्यवादः। श्यामला भगिनी। नमस्ते महोदय। नमस्कारः। कण्ठायाष्ठक् वर्णौ भुक् अव्ययात्यप् ऐषमो ह्यश्वसोऽन्यतरस्यां तीररूप्योत्तरपदादज्ञौ दिक्पूर्वपदादसंज्ञायान्यः मद्रेभ्यों उदीच्य ग्रामाच्च बह्वचोन्यन्तोदात्तात् प्रस्तोत्तरपदफलद्यदिको
पधादण कव्यादिभ्यो गोत्रे इङ् इङ् इङश्च नद्व्यच्च प्राच्य भरतेषु नद्यश्च प्राच्य भरतेषु Divya. So dakaraha, vakaraha, yakaraha. So all the three should be heard properly. Dviyachaha. व्यचः नद्व्यचः प्राच्य भरतेषु Dvyachah prachya. You have to join it. And Dvyachah prat. You have to join it. ओके नद्व्यच प्राच्य भरतेषु करेक्ट Correct. वृद्धाश्च भवतश्चाक्षसौ काश्यादिभ्यष्टिङौ वाहिकग्रामेभ्यश्च Wait, okay. Wait, sorry. Kashyadibhyashtangitau. ओके काश्यादिभ्यष्टिङौ वाहिकग्रामेभ्यश्च विभाषोषी नरेषु ओर्देशेष्ठै धन्वयोपधा धुन् Prasthottara. किञ्चित् उपरि न दृश्यते. एतद् वा प्रस्थपुर अलं ओके प्रस्थपुर ओके धन्यवादः सम्यक् उक्तं नेक्स्ट् हेतल भगिनी नमस्कारः महोदय नमस्कारः धन्वयोपदात् भूयि प्रस्थपूरवहान्ताच्च रोपदेतोः प्राचां जनपद तदवद्योश्च अवृद्धादपि बहुवचनविषयात् कच्चाग्निवक्त्रवर्तोत्तरपदात् धूमादिभ्यश्च नगरात् कुस्नप्रावीण्ययोः अरण्यान् मनुष्ये एकं क्षणं भगिनि एकं क्षणं तत्र प्रावीण्ययो दीर्घः अस्तु नगरात् कुस्नप्रावीण्ययोः So you are telling pravinyayoh. So basically you are telling vi rasva, but you are taking that nakara before itself. So pravinyayoh, pravinya. It is you are stressing na. That is, you are trying to stress na. It is not pravin. It is pravin. Stress that e kara. That is, you have to elongate e. Correct. Just think that that nyayoho is separate. It is just pravi. So pravi nyayoho, pravi nyayoho. Pravin yayoho, pravin yayoho. Pravi nyayoho. Pravin yayoho, pravin. Don't take nakara at all. Pravi nyayoho. Pravin yayoho, pravin. No, you are telling pravin yayoho. I am asking you not to take that nakara. Pravi, that's it. Pravi, nyayoho. That's it. Nyayoho. So practice like this. That V should be dirgha. Pravi, nyayoho. Nagarat kusna pravi
न्ययोः अरण्यान् मनुष्ये विपाशा कुरु युगन्धराभ्यां मद्रवृज्योः कोपधादन् कच्छादिभ्यश्च मनुष्य ततस्थ योर्वै मनुष्य तत्स्थयो मनुष्यतस्थयोर्वै तत् स्थ ततस्थ No. ततस्थ Just listen to me, don't see the text. Tat sthayoho. ततस्थयोर् No. You are trying to see the text. Close your eyes. Just listen to what I am telling. अस्तु Tat sthayoho. तस्थयोः तस्थयोः correct. अस्तु मनुष्यतस्थयोर्वै मनुष्यतस्थयोः वै Slowly it is becoming tasthayoho. You are interchanging sakara and takara. मनुष्यतस्थयोः Ah. मनुष्यतस्थयोः वै Correct. अपदातो साल्वात् गोयवाग्वोश्च गर्तोत्तरपदाच्छः कहादिभ्यश्च प्राचां कटादेः राज्ञः कच वृद्धादकेकान्तखोपधात् कन्थापलद् नगरग्रामरुदोत्तरपदात् पर्वताच्च विभाषा मनुष्ये कृकणपर्णाद् भारद्वाजे तेन Is it not seen? तेन सास्मिन् ढयि क्रमादिभ्यो जनपदे द्युप्रागपागधन्ववृत्तात् पञ्च इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः धन्यवादः धन्यवादाः. Next, Subbarao Mahodaya. Sir, namaskaram, sir. Namaste, sir. Namaskaraः. From 81, Janapade lupu. sir. Janapade lupu varanadibhyascha sharkaraya va thakchau cha nadyam matapu madvadibhyascha kumuda nadaveta sebhyod matapu nadashadat valachu शिखाया वलचु उत्करादिभ्यश्च नडादीनां कुब्च शेषे राष्ट्रावारपारात् गकौ ग्रामाध्यकयौ कत्र्यादिभ्यो ढकै ग्रीवाभ्यश्वास्यलङ्कारेषु नद्यादिभ्यो ढक् दक्षिणा पश्चात् पुरसस्त्यक कापिष्याष्पक रङ्को रमनुष्योञ्च जप्रागप रङ्को रमनुष्येण महोदय रङ्को रमनुष्येण रङ्को रमनुष्येञ्च सम्यक् जप्रागप गोदक्प्रतीचो यत् अलं महोदय नमस्ते धन्यवादः सम्यक् गीता कृष्णमूर्ति हरि ओम महोदय कुतः महोदय फ्रॉम वेयर एकोत्तरशततः धिप्रागपागुद प्रतीचो यत्
कन्थायाष्टक वर्णौक अव्ययात्यप एष मोह्यः श्वसोऽन्यतरस्यां किञ्चित् उपरि महोदय तीररूप्योत्तर Where is that? तीररूप्योत्तरपदादञ्ञौ दिक्पूर्वपदादं संज्ञायाम्यः मद्रेभ्योऽन्य उदीच्य ग्रामाच्च it is not, it is alpa pranam only, no? Udicya gramacha bahvachonto datat प्रस्थोत्तर पद पलद्यादिकोपधा दण कण्वादिभ्यो गोत्रे इञश्च न द्वय च प्राच्य भारतेषु द्व्यचः not द्वयचः. Yesterday also I read the same thing and I committed the same mistake. Nadyacha Dvaicha Prachya Bharateshu Vruddhachah Bhavatashtak Shasau Kashayadibhyashtinya. What is that? Where is that gone? काश्यादिभ्यष्टौ वाहिकग्रामेभ्यश्च विभाषोषीनरेषु आर्देशेठै वृद्धात् प्राचाम् अग्रे अपि अलम् अस्तु धन्यवादः. नेक्स्ट संपूर्णं भगिनि. नमस्कारः महोदय. नमस्कारः महोदय. नमस्कारः. आर्देशे ठङ वृद्धात् प्राचाम् और देशे ओर्देशे अस्तु क्षम्यताम्. ओर्देशे ठङ वृद्धात् प्राचाम् दन्वयोपदाद्रुङ् प्रस्थपुरवः कथमस्ति प्रस्थवकान्ता च रोपदेथोः प्राचाम् जनपद तद वद्यो च वध्योश्च महोदय वध्योश्च शकारः वद्योश्च अवृद्धादपि बहुवचन विषयात् कच्छाग्रीवत्र वर्थोत्तरपदात् धूमादिभ्यश्च नगरात् कुत्सन प्रावीण्ययोः अरण्यान् मनुष्ये विभाषा कुरु युगन्तराभ्यां मद्रवृज्योः खन कोपदाथन कच्छादिभ्यश्च मनुष्य तत्स्थयोर्वुङ्. So there, if you see Manusya tatsayor. Astu. Tatisthayor. So it is not tastha. See, for us it is easier to pronounce tastha, so we usually tell that, but it is tatistha. So take so for this for these kinds of cases itself, if you do that dvitva, it is easier to pronounce. Manushya tatsthayo tat. So there you get that extra time to tell the next syllable. So tatsthayor bun.
मनुष्य तत्स्तयोर्वुन् अपदातौ साल्वात् घोयवाग्वोच्छ गर्दोत्तर पदाच्छः कहादिभ्यच्छ प्राचां कडादेहे राज्ञः च वृद्धादकेकान्तकोपधात् कन्धापलतन कर घ्राम हृदोत्तर पदात् पर्वदाच्छ विभाषा मनुष्ये कृकन पनार्थत् भारद्वाजे कृकण एकं क्षणं कृकण पर्णात् कृकन पर्णात् परभारद्वाजे तेन सास्मिन् टङ् क्रमादिभ्यो जनपते द्युप्रागवाग् तन्व वृद्धात् पञ्च इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयपादः। धन्यवादः महोदय। धन्यवादः। लङ्कासूर्यं नमस्ते महोदय। जनपदे लुप् वर्णादिभ्यश्च शर्कराय वा ठक्चौ च एकं क्षणं भगिनि एकं क्षणं this also many people are getting mistaken. Here it is Varanadipyascha, it is not Varnadipyascha. Varana, Ra is complete, that is Gunitaksharam. So it is Varanadipyascha, it is not Varnadipyascha. वर्णादिभ्यश्च शर्कराय वा ठक्चौ च नज्यां शर्कराय वा ठक्चौ च नज्यां मतुप् मत्वादिभ्यश्च कुमुदनडवेत्तसेभ्यो मतुप् नडसेदाड्वलच् शिखाय वलच् उत्करादिभ्यश्च उपरि करोतु किञ्चित् उपरि करोतु महोदय। नडादीनां कुक्च शेषे राष्ट्रावारपारघकौ राष्ट्रावारपाराघकौ ग्रामाज्यखयो ग्रामाज्यखयो ग्रामाद्यखयो कत्र्यादिभ्यो ढकै कुलकुक्षिग्रीवाभ्य स्वास्यलङ्कारेषु नज्यादिभ्यो ढक् दक्षिणापश्चात् पुरसस्य सस्यक् कापिस्याष्पक् रङ्कोरमनुष्येण च रङ्कोरमनुष्येञ्च. It is not yena cha. रङ्कोरमनुष्येण च. See, you are telling Rankoramanushyena cha. You are telling nacha. It is mcha. That is Rankoramanusyencha. Manushyencha. Rankoramanusyencha. So it is not complete. That is halanta. Manushyen cha. Alam. Dhanyavadah. Anyone else would like to chant? Can you raise your hand? Anya kopi. Shamala Bhagini bhavatyaha samaptam kila. Shamala Bhagini. Shamala Bhagini asti va?
Okay, anyone else who would like to chant? Kindly raise your hand. Sonia. रङ्कोरमनुष्येन् च द्युप्रागपागुदः प्रतीचो यत् कण्ठायाष्ठक् वर्णौ बुक् अव्ययात्यप् ऐषमो ह्यश्वसोऽन्यतरस्यां तीररूप्योत्तरपदादन्यौ दिक्पूर्वपदादसंज्ञायान्यः मद्रेभ्योऽन्य उदीच्य ग्रामाच्च बह्वचोऽन्तोदात्तात् प्रस्थोत्तरपदपलद्यादिकोपथान्दन् कण्वादिभ्यो गोत्रे इङश्च नव्यचः प्राच्य भर्तरेषु Can you repeat that? नव्यचः प्राच्य भर्तरेषु नव्यचः Prachya Bharateshu. okay. नव्यचः प्राच्य भरतेषु Correct. वृथाच्छः भवतष्ठक्षसौ काश्यादिभ्यष्ठञ्निथौ बाहीकग्रामेभ्यश्च विभाषोऽशीनरेषु ओर्देशेऽथञ् वृत्थात् प्राचां धन्वयोपथात् बुञ् प्रस्थपुरवहान्ताच्च रोपथेतुः प्राचां जनपदतवध्योश्च अवृद्धादपि बहुवचनविषयात् Alam begini. धन्यवाद. धन्यवादः. Kanti begini. Namaskaram, Mahadev. Namaskara. 121. 121. Okay. Dhanvayopadhadvaing prasthapuravahantacch ropadheto pracham janapadatadabadhyoscha avruddhadapi bahuvachana vishayat kachagni वर्तोत्तरपदात् धूमादिभ्यश्च नगरात् कुत्सनप्रावीण्ययोः अरण्यान् मनुष्ये किञ्चित् विभाषा कुरु युगन्धराभ्यां मद्रवृज्योः कन् कोपधादन् कच्छादिभ्यश्च मनुष्यतस्तयोर्वैं अपदातौ साल्वात् गोयवाग्वोश्च गर्तोत्तरपदाच्छः गहादिभ्यश्च प्राचाङ्कटादेः राज्ञः कच वृद्धादकेकान्त कोपधात् पलदनगरग्राम हृदोत्तरपदात् पर्वताच्च विभाषा मनुष्ये कृकनपर्णाद् भारद्वाजे तेन सास्मिन् किञ्चित् not able to see तेन सास्मिन् क्रमाधिभ्यो जनपदे द्युप्रागपाग्धन्ववृद्धात् पञ्च इति पाणिनीयसूत्रपाठे चतुर्थाध्याये द्वितीयः पादः. धन्यवादः महोदय. धन्यवादाः. Next, Devabrata. Yes, Mahodaya. So, how much have you memorized? Mahodaya, until 100 memorized, Mahodaya. Till 100 in this pada. Yes, Mahodaya.
First pada you have memorized completely, right? Yes, Mahodaya. Shall I ask in between? Little more practice needed, Mahodaya. Like I'm good until 100, Mahodaya. Okay, I'll ask only till 100. Okay, Mahodaya. Okay, you can start. Okay, Mahodaya. तेन रक्तं रागात् लाक्षारोचनाः शकलकर्दमाठक् नक्षत्रेण युक्तः कालः शुभविशेषे संज्ञायां श्रवणाश्वत्थाभ्यां द्वन्द्वाच्छः दृष्टं साम कलेर्ढक् वामदेवाड्यद्यौ परिवृतो रथः पाण्डुकम्बलादिनिः द्वैपवैयाग्रादन्य कौमारा पूर्ववचने कौमारा पूर्ववचने तत्रोद्धृत तत्रोद्धृतममत्रेभ्यः Okay, you practice and come, then I will ask. Okay, Madhya. So now will you see and tell? Yes, Madhya. So from which sutra? Madhya, I'll tell from 101, Madhya. One. You can start there. Oh, sorry, screens. Now. Yes, Madhya. Yupragapa dukprati choyat Punah, again. Yupragapa gudakprati choyat Udak prati choyat. That ka is not heard. Okay, Madhya. Yupragapad udak prati choyat कंथा याष्ठक वर्णोवुक अव्ययात्यप ऐषमोह्यश्वसोऽन्यतरस्यां तीररूप्योत्तरपदादन्यौ दिक्पूर्वपदादसंज्ञायान्यः मद्रेभ्योन उदीच्य ग्रामाच्च बह्वचोन्तोदात्तात् Mahodaya, can you scroll, Mahodaya? प्रस्थोत्तरपदपलद्यादिकोपदादण् कण्वादिभ्यो गोत्रे इणश्च न्यद्व्यचः प्राच्यभरतेषु पुनः नद्व्यचः प्राच्यभरतेषु वृद्धाच्छः भवतष्ठक्षसौ काश्यादिभ्यष्ठन्यिठौ वाहिकग्रामेभ्यश्च विभाषोषि नरेषु ओर्देशोठन्य मध्ये वृद्धात् प्राचां तन्वयोपधाद्वुन्य We'll practice and come Mahodaya next session. Okay. Okay, Mahodaya. Muttulakshmi. Dhanvayopadhadvun. How much have you memorized? 60. In the first pada till 170, I think 160, 170. But I have to practice more.
Today I mean not in a position to take up from middle. The Sri Pratyaya Sutras, that is still 80, I know perfectly. The rest of it I'm still practicing. Okay. You can continue. धन्वयोपधादुन् प्रस्थपुरवहान्ताच्च रोपधेतोः प्राचां जनपदतदवध्योश्च अवृद्धादपि बहुवचनविषयात् कच्छग्निवक्त्रवर्तोत्तरपदात् धूमादिभ्यश्च नगरात् कुत्सनप्रावीण्ययोः अरण्यान्मनुष्ये विभाषा कुरु युगन्धराभ्यां मद्रवृज्योः कन कोपधादन कच्छादिभ्यश्च मनुष्यतत्स्थयोर्पुण्य अपदातौ साल्वात् गोयवाग्वोश्च गर्तोत्तरपदाच्छः गहादिभ्यश्च प्राचाङ्कटादेः राज्ञः कच वृद्धादकेकान्तखोपदात् कन्थापलदनगरग्रामहृदोत्तरपदात् पर्वताच्च विभाषा मनुष्ये कृकणपर्णाद्भारद्वाजे तेन सास्मिन् ठञ् क्रमादिभ्यो जनपदे द्युप्रागपाग्दन्ववृद्धात् पञ्च. सम्यक्. श्रीविद्या अस्ति वा? श्रीविद्या? Yes. How much have you memorized? I've at least memorized up to 140. 140, is it? Okay. Shall I ask in between? Yes. Wait, 140. There are only 145 sutras. Srividya? Yes. Okay. So you are yet to memorize the last 5 sutras. Yes. Okay. So shall I ask in between? Yes. Okay. You can start from Tena Raktam Ragat. Tena Raktam Ragat Laksharochana Shakalakardapatthak Nakshatrena Yuktah Kalah Lubavisheshe Sanjnayam Shravanashvathabhyam Dvandvachah Drishtam Sama Kalerdhak Vamadevadyadyau Parivruto Rathah Pandukambaladiniः द्वैपवैयाघ्रादन्य कौमारापूर्ववचने तत्रोद्धृतममत्रेभ्यः Yat. स्थण्डिलाच्छ What? Yat. Yat. वायुवृतुपितृषसो यत् द्यावा पृथिवीषु नासीरमरुत्वदग्निशोमवास्तोष्पतिगृहमेधाच्छ च अग्नेर्ढक् कालेभ्यो भववत् महाराजप्रोष्ठपदाठ्य पितृव्यमातुलमातामहपितामहाः तस्य समूहः भिक्षादिभ्योन् गोत्रोक्षोष्ट्रोरभ्रराजराजन्य
राजपुत्रवत्स मनुष्यजाद्पुण्य यः केदाराद्य यः यः पाशादिभ्यो यः खलगोरथात् इनित्रकट्यश्च खलगो tell the sutra again khala गोरथात् तथात् okay continue इनित्रकट्यश्च विषयो देशे राजन्यादिभ्यो पुण्य भौरिक्याद्यैषु कार्यादिभ्यो विधल्भक्तलौ सोऽस्यादिरिति तद्विषयाणि छन्दो ब्राह्मणानि च तद्विषयाणि तदस्मिन्नस्तीति देशे तन्नास्ति तेन निर्वृत्तं तस्य रोणी निवासः What? रोणीकोपधाच्च मुञ्चन् कठजिलसे निरढन्यय भक्तिनिन्य कण्ठकोरीहणकृशाश्वर्ष्य कुमुदकाशतृण प्रेक्षाश्मसखि सङ्काशबलपक्षकर्ण सुतङ्गमप्रगदिन्वराः कुमुदादिभ्यः जनपदे लुप् वरणादिभ्यश्च What? कुक्च नडादीनां कुक्च शेषे after शेषे. Can you move the screen down? I can't see it. Rashtra. You are telling from memory, right? Why do you need screen? What? You are telling out of memory, right? Why do you need screen? Yeah, I'm thinking I forgot. Okay. Rashtra. Don't ask such difficult questions for Sivya Amogha. We will only ask her from the first sutra, from the continuous sutras. Let her tell. सा कण्ठस्थीकृतवती इति उक्तवती तत्र अस्तु तस्याः सामर्थ्यम् अस्ति इति वयं जानीमः अस्तु अग्रे गच्छामः Shreya, can you tell Rashtra? Okay. We can stop. विहान अस्ति वा राम सरस्मि अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीयः पादः अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीयः पादः अथ पाणिनीय सूत्रपाठे चतुर्थाध्याये तृतीयः पादः युष्मदस्मदोरन्यतरस्याङ्खै च युष्मदस्मदोरन्यतरस्याङ्खै च तस्मिन्नणि च युष्माकमस्माकम् युष्माकास्माकौ तस्मिन्नणि च युष्माकास्माकौ तस्मिन्नणि च युष्माकास्माकौ तव कमकावेकवचने अर्धाद्यत् परावराधमोत्तमपूर्वाच्च दिक्पूर्वपदार्थै च ग्रामजनपदैकदेशादैठयौ मध्याह्नमः असाम्प्रतिके द्वीपादनुसमुद्रयै
द्विपादनुसमुद्रयै कालाठै कालाठै श्राद्धे शरदः श्राद्धे शरदः विभाषारोगातपयोः विभाषारोगातपयोः निशाप्रदोषाभ्यां च निशाप्रदोषाभ्यां च श्वसस्तुट् श्वसस्तुच्च सन्धिवेलादृतुनक्षत्रेभ्योऽन् सन्धिवेलाद्रितुनक्षत्रेभ्योऽन् प्रावृषएण्यः प्रावृषएण्यः पुनः सन्धिवेलाद् एकवारं वदतु सन्धिवेलाद्रितुनक्षत्रेभ्योऽन् सन्धिवेलादि ऋतु सन्धिवेलाद्रियुतु नक्षत्रेभ्योऽन् सन्धिवेलाद्रितुनक्षत्रेभ्योऽन् ययिरु सन्धिवेलाद्रियुतु सन्धिवेलाद्रितुनक्षत्रेभ्योऽन् उत्तमम् प्रावृषएण्यः वर्षाभ्यष्टक् छन्दसिठै वसन्ताच्च हेमन्ताच्च सर्वत्राञ्च तलोपश्च सायं चिरं प्राह्णे प्रगेव्ययेभ्यः ट्युट्युलौ तुट्च सायं चिरं प्राह्णे प्रगेव्ययेभ्यष्ट्युट्युलौ तुच्च सायं चिरं प्राह्णे प्रगेव्ययेभ्यष्ट्युट्युलौ तुच्च विभाषापूर्वाह्नापराह्नाभ्यां तत्र जातः प्रावृषष्ठप् संज्ञायां शरदो वै पूर्वाह्नापराह्नार्द्रामूलप्रदोषावस्कराद्वन् पथः पन्थ च अमावास्या वा क्षम्यतां भवानेव सम्यक् उक्तवान् अमावास्याया वा अच सिन्ध्वपकराभ्याङ्कन् अणन्यौ च सविष्ठा फल्गुन्यनुराधा स्वाति तिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् शविष्ठा फल्गुन्यनुराधा स्वाति तिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् शविष्ठा फल्गुन्यनुराधा स्वाति तिष्य पुनर्वसु हस्तविशाखाषाढा बहुलाल्लुक् स्थानान्तरगोशालाखरशालाश्च स्थानान्तगोशालखरशालाच्च वत्सशालाभिजिद् अश्वयुग क्षतभिषजो वा वत्सशालाभिजिदश्वयुक्क्षतभिषजो वा वत्सशालाभिजिदश्वयुक्क्षतभिषजो वा वत्सशालाभिजश्वयुक्क्षतभिषजो वा
वत्सशालाभिजिदश्वयुक्छतभिषजो वा वत्सशालाभिजिदश्वयुक्छतभिषजो वा नक्षत्रेभ्यो बहुलं नक्षत्रेभ्यो बहुलं कृतलब्धक्रीतकुशलाः कृतलब्धक्रीतकुशलाः प्रायभवः प्रायभवः उपजानूपकर्णोपनिवेष्टक सम्भूते कोषाढ्यै कालात् साधुपुष्प्यत्पच्यमानेषु कालात् साधुपुष्प्यत्पच्यमानेषु उक्ते च आश्वयुज्यावुञ् ग्रीष्मवसन्तादन्यतरस्यां देयं ऋणे कलाप्यश्वत्थयवबुसाद्वुन् ग्रीष्मावरसमाद्वुञ् संवत्सराग्रहायणीभ्याण्ठै च व्याहरति मृगः तदस्य सोढम् तत्र भवः दिगादिभ्यो यत् शरीरावयवाच्च धृतिकुक्षिकलशिवस्त्यस्त्यहेर्ढञ् ग्रीवाभ्योञ्च गम्भीराञ्यः अव्ययीभावाच्च अन्तःपूर्वपदार्थैः ग्रामात् पर्यनुपूर्वात् जिह्वामूलाङ्गुलेश्चः वर्गान्ताच्च अशब्दे यत्खावन्यतरस्यां कर्णललाटात् कनललाटात् तस्य व्याख्यान इति च व्याख्यातव्यनाम्नः बह्वचोन्तोदात्ताठ्ठै क्रतुयज्ञेभ्यश्च अध्यायेष्वे वर्षेः पौरोडाशात् छन्दसो यदणौ द्व्यजृत्
ब्राह्मणर्क एकनिमिषं द्व्यज एकनिमिषम् अस्तु द्व्यज्ऋत् ब्राह्मणर्क प्रथमाध्वर पुरश्चरण नामाख्याताटक द्व्यजृद्ब्राह्मणप्रथमाध्वर पुरश्चरणनामाख्याताट्ठक् द्व्यजृद्ब्राह्मणप्रथमाध्वर पुरश्चरणनामाख्याताट्ठक् अण्डृगयनादिभ्यः अण्डृगयनादिभ्यः तत आगतः ठगायस्थानेभ्यः शुण्डिकादिभ्योऽण् विद्यायोनिसम्बन्धेभ्यो वुञ् विद्यायोनिसम्बन्धेभ्यो वुञ् ऋतष्ठै पितुर्यच्च गोत्रादङ्कवत् हेतुमनुष्येभ्योऽन्यतरस्यां रूप्यः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः इति पाणिनीयसूत्रपाठे चतुर्थाध्याये तृतीयः पादः तृतीयः पादस्य प्रथमो भागः तृतीयः पादस्य प्रथमो भागः एवं स्थापयामः तृतीयः पादः न समाप्तं खलु अस्तु लोकाः समस्ताः सुखिनो भवन्तु येन अक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः सर्वेभ्यः नमस्काराः राम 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 सर्वे श्रद्धया आगच्छन्ति पठन्ति सर्वेभ्यः नमस्काराः पुनः मंगलवासरे अग्रिमसप्ताहे मिलामः धन्यवादः राम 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 धन्यवादः धन्यवादः महोदय।